ओम श्री गुरुभ्यो नमः हरिः ओम ओम ब्रह्मज्ञानं प्रथमं पुरस्तात् विषीमतः सुरुचो वेनावः स बुद्धिया उपमास्य विष्टाः सतश्च योनिमसतश्च विवः पिता विराजा मृषभोरयीणाम् अन्तरिक्षं विश्वरूप आविवेशा तमर्कैरभ्यर्चन्ति वत्सं ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवान् जनयत् ब्रह्मविश्वमिदं जगत् ब्रह्मनक्षत्रनिर्मितं ब्रह्मब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठं तेन को अर्हति स्पर्धितुं ब्रह्मन् देवास्त्रयस्त्रुगुंशत् ब्रह्मन्निन्द्रप्रजापति ब्रह्मन् हविष्वा भूतानि नावीवान्तसमाहिता चतस्र आशा प्रचरन्त्वज्ञयः इमं नो यज्ञं नयतु प्रजानन् घृतं पिबन्नजरगुं सुवीरम् ब्रह्म समिद्भवत्याहुतीनाम् ॐ परमेश्वराय विद्महे परतत्त्वाय धीमहि तन्नो ब्रह्म प्रचोदयात् ॐ तत्पुरुषाय विद्महे चतुर्मुखाय धीमहि तन्नो ब्रह्म प्रचोदयात् ॐ शान्ति शान्ति शान्तिः हरिः ॐ।